श्री संकटहरण पार्श्वनाथ जिन मंदिर, राणा प्रताप बाग, दिल्ली, जहां हर संकट हर जाता है, जहां हर मनोकामना पूर्ण होती है। भारत की राजधानी दिल्ली के राणा प्रताप बाग मुख्य जीटी करनाल रोड पर स्थित है श्री संकटहरण पार्श्वनाथ जिन मंदिर, जो श्रद्धा, भक्ति और आस्था का अनुपम केंद्र है। प्रतिदिन लगभग 500 से 600 श्रद्धालु यहां दर्शन वंदन के लिए आते हैं और अपने जीवन के कष्टों से मुक्ति का अनुभव करते हैं। ये मंदिर 23वें तीर्थंकर भगवान श्री पार्श्वनाथ को समर्पित है, जिनकी करुणा से ही ये स्थल देश भर में संकटहरण पार्श्वनाथ जिन मंदिर के नाम से प्रसिद्ध हो चुका है। मंदिर की भव्यता और आध्यात्मिक अलौकिकता। परम पूज्य संत शिरोमणि आचार्य श्री 108 विद्यासागर जी महाराज एवं परम पूज्य उपाध्याय श्री 108 डॉक्टर गुप्ती सागर जी महाराज के पावन निर्देशन में निर्मित ये मंदिर बेहद ही खूबसूरत व चमत्कारी है। जैसे ही आप मुख्य द्वार से प्रवेश करते हैं, श्रद्धालु स्वतः ही नतमस्तक हो जाता है। श्वेत पाषाण से निर्मित ये मंदिर अपनी अद्भुत नक्काशी, विशालता और दिव्यता के कारण हर आगंतुक को आध्यात्मिक आनंद से भर देता है। मूल नायक काले पाषाण में विराजमान सप्तफणी भगवान श्री पार्श्वनाथ हैं, जिनके दर्शन मात्र से ही संकट दूर होते हैं, मन शांत होता है और जीवन में मंगल ऊर्जा का संचार होता है। मंदिर परिसर में भगवान आदिनाथ, भगवान महावीर सहित अन्य तीर्थंकरों की अति सुंदर प्रतिमाएं भी विराजित हैं। साथ ही अष्टधातु से निर्मित 24 की प्रत्येक प्रतिमा लगभग 450 किलोग्राम वजनी है, जिनके दर्शन से अपार पुण्य का लाभ मिलता है। गुरुवर की उपस्थिति का सजीव अनुभव। मंदिर में स्थित विशाल हॉल में परम पूज्य आचार्य श्री 108 विद्यासागर जी महाराज की प्रतिमा एवं चरण चिन्ह स्थापित हैं। गुरुदेव की प्रतिमा जी इतनी जीवंत और आकर्षक है कि प्रत्येक भक्त को ऐसा अनुभव होता है मानो स्वयं गुरुदेव सम्मुख उपस्थित हों। इस हॉल में एक साथ 800 से 1000 श्रद्धालुओं के बैठने की व्यवस्था है, जहां सत्संग, प्रवचन और भक्ति सभाएं आयोजित होती रहती हैं। यहां लगभग 1200 गज में मंदिर परिसर, 1000 गज में हॉल, भोजनशाला एवं 23 आधुनिक कमरे युक्त यात्री निवास का निर्माण किया जा रहा है। साथ ही 60 से 70 पिच्छीधारी साधु संतों के ठहरने की भी श्रेष्ठतम व्यवस्था की जा रही है। भगवान पार्श्वनाथ की पावन भूमि पर वर्तमान में आधुनिक हॉस्पिटल का निर्माण कार्य प्रगति पर है, जो जन सेवा और जीव दयामय उद्देश्य से प्रेरित है। आप भी इस पुण्य कार्य में अपनी चंचला लक्ष्मी का सदुपयोग कर आजीवन पुण्य संचय के अधिकारी बने। सहयोग विवरण। हॉस्पिटल के साथ में अभी 500 गज जगह और है, उसे भी लेना है। इसका 1 गज भूमि हेतु सहयोग राशि 90,000 रुपए है। आप अपने परिवार की ओर से 1, 2, 5 या 11 गज की राशि देकर पुण्य का लाभ ले सकते हैं। बाहर से आने वाले बच्चों को रखने के लिए 23 कमरों का निर्माण किया जा रहा है, जिसमें एक कमरा निर्माण हेतु सहयोग राशि 5 लाख रुपए की है। कमरे के बाहर आपके परिवार का नाम लिखा जाएगा। विशेष शांति धारा हेतु राशि 11,000 रुपए। आपका हर सहयोग, चाहे छोटा या बड़ा, भगवान पार्श्वनाथ की कृपा और आपके जीवन में सुख शांति का सेतु बनेगा। सहयोग राशि भेजने के लिए बैंक विवरण, अकाउंट नेम संकट हरण भगवान पार्श्वनाथ जिन मंदिर, अकाउंट नंबर 6937825572, IFSC code IDB000P156, bank name Indian bank, Preet Vihar branch. Note: सहयोग राशि भेजने के पश्चात कृपया बैंक स्लिप की फोटो नीचे दिए गए नंबरों पर अवश्य भेजें। अधिक जानकारी हेतु संपर्क करें अध्यक्ष पवन जैन गोधा 7011983128, कोषाध्यक्ष अमित जैन 9312607071। आपका हर अंशदान एक दिव्य निर्माण की ओर है एक कदम। आइए मिलकर बनाएं ऐसा तीर्थ जहां हर आत्मा को शांति, श्रद्धा और सेवा का साकार अनुभव मिले। ओम ह्रीं श्री वृष्वादिवीरान्ताञ्जलिं स्नपयामः। ओम ह्रीं श्री वृष्वादिवीरान्ताञ्जलिं स्नपयामः। बोलिए आचार्य भगवान श्री विद्यासागर जी महामुनि राज की जय। बोलिए संकटहरण प्रणेता उपाध्याय श्री गुप्ती सागर जी महामुनि राज की। जिन परिवारों के द्वारा यहाँ पर नित्य प्रतिदिन शांति धारा करवाई जाती है, उन परिवारों के नाम श्रीमान अजय जी जैन, चारू जैन, अमन जैन, ईशिता जैन, अबीर जैन परिवार राणा प्रताप बाग, शिल्पी जैन, अंश जैन परिवार राणा प्रताप बाग, श्री अशोक जी, रजनी जी जैन, नरेंद्र जी, संगीता जी जैन, जगजोत ट्रेडर्स परिवार राणा प्रताप बाग, श्रीमती शकुंतला गोदा परिवार, पवन प्रीति, अंकुर तिस्ला, रिद्धि सिद्धि गोदा, सिमरन दीपांशु पाटोदी परिवार शक्तिनगर, श्रीमती रुक्मणी देवी सोनी, वीरेंद्र जी, पायल जी, रिश्वी, टिया व आर्या सोनी, आर्या ट्रेडर्स परिवार प्रीत विहार, स्वर्गीय श्री कमल चंद जी जैन, श्रीमती मैना सुंदरी जैन, सुनील जैन, स्वाति जैन सह परिवार सीसी कॉलोनी, नसीब सोनी, ममता, नीतू, मनीत, पीयूष, लोहित, पलक, स्मिता, रिद्धि सह परिवार गुड़मंडी, श्री भूपत राय अमृतलाल मोदी, श्रीमती रंजना बहन भूपत राय मोदी, श्रीमती ख्याति हेमंत सावत चिरंजीव हेतवी भूपत राय मोदी, स्वर्गीय श्रीमती ऊषा जैन परिवार, श्रीमान अजय जी जैन, रितु जैन, रोनित मुस्कान जैन, अनीशा साहिल जैन, श्याम भवी जैन परिवार शक्तिनगर, श्रीमान सुरेश जी जैन, नरेश जी जैन सह परिवार खिलौने वाला परिवार रूपनगर, श्रीमती शकुंतला जी जैन सह परिवार बुद्धा अपार्टमेंट, श्रीमती शकुंतला गोदा परिवार, राजेंद्र मीना, नैन्सी, अभिषेक गोदा, रुचि पुलकित सेठी, अभिषा सेठी परिवार शक्तिनगर, श्रीमान मुकेश जी जैन, सुनीता जी जैन, नितिन जैन, रिम्पी जैन, ऋषिका भाविका परिवार जेपी पेंट्स परिवार, श्रीमती संतोष जी, अनुज जी, शीतल जी, अतिशय जी जैन परिवार जैन कॉलोनी, श्री रविंद्र प्रसाद जी, वीना जी, प्रवीण जी, राजीव जी, पूजा, अरुण, निधि, सम्यक, शौर्य, रोहन सह परिवार राणा प्रताप बाग, श्रीमान प्रवीण जी जैन, शिल्पी जैन, राजेश, निपा, जीवेश, रुसिल, प्रणवी, व्योमिका पाटनी परिवार अशोक विहार। ओम ह्रीं श्री स्नेपन पीठिताय जिनार्गम निर्वपामेते स्वाहा। कर्म प्रबंध निगड़े रपिहीन ताप्ता ज्ञात्वापि भक्तिवशते परमादिदेवं त्वां सीय कल्मष गणोन्मथ नाय देवं शुद्धोदकै रविनयामि महाभिषेकम्। ॐ क्लीं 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 ह्रीं हरं वां मां मां तां तां पां वां वां मां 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 तां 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 पां पां जां जां जीं जीं द्रां द्रां द्रीं द्रीं द्रावे द्रावे नमो हरते भगवते श्रीमते पवित्र जलेन जिनाभिषेकयामि ते स्वाहा। ॐ नमः सिद्धेभ्ये, ॐ नमः सिद्धेभ्ये, ॐ नमः सिद्धेभ्ये। चतुर्गति कविनाशना भवतु भवतु भवतु। ओम ह्रीं श्रीं क्लीं हरमसि अवसानात् विद्याये नमो अरियन्ताणाम् ओम सर्वशान्तिं कुरु कुरु स्वाहा। ओम नमो अरते भगवते श्रीमते प्रक्षिण दोष कलमसाय दिव्य ज्योति मूर्तिये नमः। श्री शांतिनाथाय शांति कराय सर्व पाप नाशनाय सर्व विघ्न विनाशनाय सर्व रोग मृत्यु विनाशनाय सर्व कम रोग विनाशनाय सर्व चामडामर विनाशनाय ओम ग्राम ग्रीम ओम ओम असियाउसा अरम नमः सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं जग शांति कराय श्री शांतिनाथाय नमः। सर्वोपद्रव शांतिं कुरु कुरु स्वाहा। ओम ह्रीं जग शांति कराय श्री शांतिनाथाय नमः। सर्वोपद्रव शांतिं कुरु कुरु स्वाहा। ओम ह्रीं जग शांति कराय श्री शांतिनाथाय नमः। सर्वोपद्रव शांतिं कुरु कुरु स्वाहा। संपूजकानां प्रतिपालकानां यतेन्द्र सामान तपोदधानां देशस्य राष्ट्रस्य पुरस्य राज्ञा करोतु शान्तिं भगवान् जिनेन्द्र करोतु शान्तिं भगवान् जिनेन्द्र करोतु शान्तिं भगवान जिनेन्द्र। जय बोलिए श्री शांतिनाथ भगवान की जय। ये आगे वाली प्रतिमा कौन से भगवान की है? आदिनाथ भगवान की ना। उदक चंदन तंदुल पुष्प कई चरु सुदीप सुधूप फलार्घ कई धवल मंगल गान रवा कुले जिन ग्रहे जिन नाथ महम यजे। ओम ह्रीं साक्षात वेदियों में विराजमान 24 जिनेन्द्राय अभिषेकांतरे मस्तकोपरि शांतिधारे नक्पत प्राप्ते अर्घम निर्पामते स्वाहा।